पुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचा यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् हृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् क्षसान्तक यशोजयं च मे देही शत्रून्नाशनाशया स्वाश्रिता नामभयदं या नाम एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवें नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय ते जन्ममृत् शुभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणि यतनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्धूला सर्पवृत् हृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय सोलङ्घितमहाब्दये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् राक्षसान्तक यशो जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवें नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा निमग्नाय महीयसे आञ्जनीयाय शूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्धूला सर्पवृत् शिखभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा हनुमान् क्षसान्तक यशो जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवें नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनीयाय शूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् चिकभीहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाब्दये बलिनामग्रग्रण्याय नमो न पाहि मारुते हनुमान् क्षसान्तक यशोजयं च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवें नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय गतिनिर्जितवाताया गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनीयाय शूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणी यक्ष सर्पवृत् चिकभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् क्षसान्तक यशोजयं जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवें नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय सचिवायते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचा भयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् शिकभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाधये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वामेवासु हनुमान् रा क्षसान्तक यशोजयं जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवें नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् शिखभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाभये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् क्षसान्तक यशोजयं च मे देही शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवेत् इति मन्त्रात्मकं श्रीमारुतिस्तोत्रं सम्पूर्णम्